नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम। नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते नमः। रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवा यक्षासुरा सिद्धा नागा गन्धर्व किन्नरा पिशाचा राक्षसाश्चैव मनुष्या पशवश्च ये। पक्षिणस्था।